नमो नमः मित्राणि ग्रामे संसार गायन्ति इत्यस्मिन् यूनालिकतः सर्वेषां स्वागतं। भवतां कृते एकः सुखसमाचारः अस्ति। ये सन्देशपत्रिकायाः ग्राहकाः न अभवन् पठितुमिच्छन्ति, गृहमपि पत्रिकां न आगच्छति, तेषां कृते महान् अवसरः अस्ति। भवन्तः अत्रैव द्रष्टुं शक्नुवन्ति, अपि च पठितुं शक्नुवन्ति। अतः सर्वे ध्यानेन पश्यन्तु, शृण्वन्तु च। ये नूतनाः सन्ति ते सब्स्क्रैब् कृत्वा स्थापयन्तु इति। आगच्छन्तु, वयं सर्वे पठामः। परोपकारचक्रं सम्पादकः सुकृत्। लण्डन् नगरे घटिता घटना एषा। कश्चन बालकः आकटिप्रदेशं पङ्के निमग्नः आसीत्। तत् दृष्ट्वा कश्चन सज्जनः तं रक्षितुं प्रयत्नं कृतवान्। पङ्कात् बहिः निष्कास्य स्नानादिकं कारयित्वा सः तं बालकं ततः प्रेषितवान्। परेद्यवि किञ्चन महत् कार्यानं बालरक्षकस्य फ्लेमिङ्गस्य गृहस्य पुरतः आगत्य स्थितम्। कार्यानेन आगतः रैण्डोल्फ् चर्चिल् वर्यः कृतज्ञताम् आविष्कृत्य, भवान् ह्यः यं बालकं पङ्कात् रक्षितवान् सः मम पुत्रः, भवते किं ददामि इति पृष्टवान्। मया तु तत् कार्यं मानवता बुद्ध्या कृतं, न तु प्रतिफलापेक्षया इति नम्रतया अवदत् फ्लेमिङ्गः। पारितोषिकादिकं निराकृतवान्। तावता कश्चन बालः गृहात् बहिः आगच्छन् दृष्टः। एषः कः इति पृष्टे मम पुत्रः इति फ्लेमिङ्गेन परिचयः कारितः। चर्चिल् वर्यः अवदत्, एषः बालकः अपि मम पुत्रेण सह पठिष्यति। शिक्षणस्य समग्रव्यवस्थाम् अहं करिष्यामि इति। तयोः द्वयोः अपि वैद्यकीयं शिक्षणं प्रसिद्धे महाविद्यालये सम्पन्नम्। फ्लेमिङ्ग् पुत्रः अग्रे अलेक्साण्डर् फ्लेमिङ्ग् नाम्ना प्रसिद्धः जातः। 1928 तमे वर्षे सः पेन्सिलिन् नामकं प्रातिजैविकम् औषधम् आविष्कृतवान्। चर्चिल् पुत्रः कदाचित् निमोनिया रोगेण ग्रस्तः अभवत्। पेन्सिलिन् औषधेन एव सः प्राणापायात् रक्षितः। सः अग्रे विन्स्टन् चर्चिल् नाम्ना ख्यातः सन् 1940 तः 1955 पर्यन्तं प्रधानमन्त्रिरूपेण कार्यं कृतवान्। 1945 तमे वर्षे पेन्सिलिन् अन्वेषणार्थम् अलेक्साण्डर् फ्लेमिङ्गः नोबेल् प्रशस्त्या सम्मानितः। औषध उद्योगिनः औषधस्य स्वाम्याधिकारं स्वीकर्तुम् इष्टवन्तः। तदर्थं कोटिशः रूप्यकाणि दातुं ते सज्जाः आसन्। किन्तु लोकोपकारार्थं निर्मितस्य अस्य निमित्तं धनं स्वीकर्तुं न इच्छामि इति उक्त्वा धनस्वीकरणं निराकृतवान् फ्लेमिङ्गः। द्वितीयमहायुद्धे अनेन औषधेन उपविंशलक्षजनाः रक्षणं प्राप्तवन्तः। इदानीं सत्यघटनाधारिता कथां शृणुमः, पठामः च। कृष्णः कमलशर्मा, अहं शाकानि क्रेतुं गच्छामि, भवान् किञ्चित् कालम् अत्र तिष्ठतु इति उक्त्वा गौतमः गृहतः निर्गतवान्। पुरतः विद्यमानं दूरदर्शनं पश्यन् अहं गौतमस्य मात्रा सह जल्पनं कुर्वन् उपाविशम्। 2-3 निमेषाभ्यन्तरे एव गौतमः गृहं प्रत्यागतवान्, परन्तु तस्य स्यूते शाकानि न आसन्। माता पृष्टवती, गौतम, एतावत् शीघ्रं रिक्तहस्ततया किमर्थम् आगतवान् भवान्? गौतमः अवदत्, मातः, शाकं न, अपि तु अन्यत् किमपि आनीतवान् अस्मि। मया पृष्टं, किम् आनीतम्? स्वस्य शयनप्रकोष्ठं प्रविशन् गौतमः, भवान् प्रतीक्षां करोतु, अहम् अचिरात् एव प्रत्यागत्य विस्तरेण सर्वं वदिष्यामि
इति वदन् पुनः गृहात् निर्गतवान्। माता अहं च किं प्रवृत्तम् इति अजानन्तौ तस्य आगमनस्य प्रतीक्षां कुर्वन्तौ तत्रैव स्थितवन्तौ। अर्धघण्टानन्तरं कार्यं सम्पाद्य गौतमः गृहं प्रत्यागतवान्। हस्तपादं प्रक्षाल्य प्रोत्थेन मार्जयन् सः अवदत्, मातः, अल्पाहारः सिद्धः चेत् परिवेशयतु कृपया। अस्तु, सिद्धः अस्ति अल्पाहारः, पाकशालामेव आगच्छताम्, तत्रैव ददामि इति सूचितवती माता। पाकशालायाः कोणे स्थापितयोः आसन्दयोः उपरि आवाम् उपविष्टौ। माता अल्पाहारं परिविष्टवती। अल्पाहारं भक्षयन् अहम् उक्तवान्, इदानीं विस्तरेण वद तावत्, सः कः विषयः इति। मात्रा उक्तं, ममापि श्रोतुम् इच्छा अस्ति। गौतमः दीर्घं निःश्वस्य कथनमारभत। यदा अहं मार्गं प्राप्तवान् तदा तत्र कश्चन पुरातन वस्तुक्रेता उच्चैः उद्घोषयन् आसीत्, अस्ति किं पुरातनं प्रपुः, पुरातनं प्लास्टिक् वस्तु, पुरातनानि कागदानि वा इति। सः शकटं नुदन् पुनः पुनः तानि वाक्यानि उच्चारयति स्म। तस्य शकटे मम दृष्टिः पतिता। तत्र किमपि पुस्तकाकारं वस्तु मया दृष्टम्। मया उक्तं, भो भ्रातः, क्षणं तिष्ठ, किमपि वस्तु लभ्येत इति चिन्तयन् सः तत्रैव स्थितवान्। तस्य समीपं गत्वा अहं पृष्टवान्, एतत् पुस्तकं कुतः आनीतवान् भवान्? सः उक्तवान्, अमुकवीथ्याम् अमुकगृहतः प्राप्तं मया इति। भवता कति रूप्यकाणि दत्तानि इति पृष्टं मया। सः अवदत्, प्रति किलो 5 रूप्यकाणि। मया उक्तम्, अस्तु, अहं तोलनं न करोमि, 50 रूप्यकाणि भवते ददामि, पुस्तकं मह्यं ददातु इति। आश्चर्येण मम मुखं पश्यन् सः अवदत्, अस्मिन् पुस्तके किम् अस्ति? 15 निमेषेभ्यः पूर्वं 20 रूप्यकैः क्रीताय पुस्तकाय भवान् 50 रूप्यकाणि दातुं सज्जः? अहं स्मितं कृत्वा तस्मै धनं प्रदाय गृहे पुस्तकं संस्थाप्य शाकानि आनेतुं गतवान्। जानन्ति किं भवन्तः तत् किं पुस्तकमिति? तत् अस्ति शिवमहापुराणम्। मम मुखात् मातुः मुखात् च सहसा हे राम, हे कृष्ण इत्यादीनि पदानि निसृतानि। अल्पाहारं समाप्य गौतमः पृच्छत्, भवान् आगच्छति किं मया सह? कुत्र गन्तव्यम्? तेन पुरातनवस्तुक्रेत्रा यत् स्थानमुक्तं तत्रत्यां स्थितिं ज्ञातुम्। भवान् गत्वा आगच्छतु, मम अन्यत् कार्यमस्ति, इदानीमेव करणीयं तत् सम्पाद्य अत्रैव आगच्छामि। माता उक्तवती, अद्यतनं मध्याह्नभोजनम् अत्रैव भवतु। अस्तु मातः, भवत्सदृश्यः मातरः अन्ति इति कारणेन एव मादृशाः पूर्णकालिकाः कदापि अभुक्त्वा शयनं न कुर्वन्ति। समये आगन्तव्यम्, उभाभ्यामपि विलम्बेन आगम्येत चेत् शीतलमेव भोजनं परिवेशयिष्यामि इति हसन्ती उक्तवती माता। भोजनं कुर्वन्नेव अहं पृष्टवान्, तेन क्रेत्रा उक्तं गृहं गतवान् वा भवान्? महोदय, महतः खेदस्य विषयः अस्ति। तेन पुरातनवस्तुक्रेत्रा उक्तं सत्यमेव आसीत्। तेन यत् गृहं सूचितं तत्र कश्चन महासंस्कृतविद्वान् आसीत्। सः भाषणेषु सर्वदा वदति स्म, संस्कृतं सर्वैः पठनीयम् इति। सः बहून् जनान् संस्कृतं पाठितवान्। संस्कृतशिक्षकत्वेन उत्तमा ख्यातिः अपि आसीत् तस्य। सः तु 30 वर्षेभ्यः पूर्वं दिवङ्गतः। तस्य कार्यस्य प्रशंसां विद्वांसः सर्वदा कुर्वन्ति। तस्य पुत्रेण सह सम्भाषणावसरे एतत् सर्वमहं ज्ञातवान्। ते 4 भ्रातरः, एका भगिनी च। एषः पुत्रः एव प्राचीने नूतनतया निर्मिते गृहे निवसति। अन्ये भ्रातरः स्वीयं गृहं निर्माय अन्यत्र निवसन्ति। भगिन्याः विवाहः अपि अभवत्। पुत्रः वैद्यः, तदीयौ भ्रातरौ अभियन्तारौ। एकः भ्राता वाणिज्यं करोति, भगिनी विज्ञानशिक्षिका।
भवत्सु कोऽपि संस्कृतं न पठितवान् किम् इति मया पृष्टः सः पुत्रः अवदत् पितरौ बहु कष्टं सोढ्वा अस्मान् एतां स्थितिं प्रापितवन्तौ। अस्माकं गृहम् आगत्य अपि बहवः छात्राः संस्कृतं पठन्ति स्म। अन्यान् सर्वान् पिता संस्कृतं प्रति प्रेरयति स्म, किन्तु सः अस्मान् कदापि न पीडितवान् संस्कृतं पठनीयमिति उक्त्वा। अद्य प्रातः कश्चन पुरातनवस्तुक्रेता भवतः गृहात् एकं पुस्तकं क्रीत्वा नीतवान् किम् इति ज्ञातुमेव अहम् आगतवान् इति मया यदा उक्तं तदा सः अवदत् आम्, अहमेव विक्रीतवान् तत्। तादृशानि अत्र संस्थाप्य किं कुर्याम्? तादृशानि अनुपयोगीनि पुस्तकानि इतः पूर्वमपि मया बहूनि विक्रीतानि। स्थलं न्यूनमस्ति। एतानि अपसार्य शोकेस् निर्माप्य डायनासोर्, टोरेडो, डोरेमन् इत्यादीनि शोभावह वस्तूनि स्थापयिष्यामि इति चिन्तयन् अस्मि। गौतमः वदन्नासीत्। गौतमस्य माता नेत्राभ्याम् अश्रूणि स्रावयन्ती दिवङ्गतस्य पत्युः चित्रं पश्यन्ती अवदत् श्वः अस्मत्पुत्रपौत्रादयः अपि अस्मदीयानां पुस्तकादीनां वस्तूनां विक्रयणं न करिष्यन्ति इत्यत्र कः विश्वासः? एतादृश्याः घटनायाः कारणस्य उत्तरदायी कः? संस्कृतस्य दुर्लभग्रन्थानाम् एकैकम् अपि पृष्ठं मार्गपार्श्वे खाद्यखादनाय उपयुज्य क्षिपन्ति चेत् कुत्रचित् तेषां पृष्ठानाम् उपरि शुनकः मूत्रत्यागं करोति चेत् च तानि पृष्ठानि रुदन्ति वदेयुः मामुद्धर इति। को वा का वा उद्धरेत्? धन्यवादः। नूतनचलच्चित्रेण सह पुनः मिलामः।